महामृत्युञ्जय देवाय नमः। अथ महामृत्युञ्जय स्तुतिः। ॐ देवादिदेव देवेश सर्वप्राणभूताम्बर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्य प्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रय महाकाल मृत्युं जेतुं न संशयः। प्रबुद्ध्यो च प्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूताम्बर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां। मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्य प्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रय महाकाल मृत्युं जेतुं न संशयः। प्रबुद्धो चाप्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूतांबर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुता बुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्य प्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रय महाकाल मृत्युं जेतुं न संशयः। प्रबुद्धो चाप्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूतांबर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुता। तथाश्विनिसुतावुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्य प्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रय महाकाल मृत्युं जेतुं न संशयः। प्रबुद्धो च प्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूतांबर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुतावुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्य प्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रय महाकाल मृत्युं जेतुं न संशयः। प्रबुद्धो च प्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूतांबर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै। मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा। साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्यप्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रयमहाकाल मृत्युं जेतुं न संशयः। प्रबुद्ध्यो चाप्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूताम्बर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा। साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्यप्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रयमहाकाल मृत्युं जेतुं न संशयः। प्रबुद्ध्यो चाप्रबुद्धे च त्वमेव सृज्यते जगत्। सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि। ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूताम्बर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्यप्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रयमहाकाल मृत्युं जेतुं न संशयः। प्रबुद्ध्यो च प्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि। ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूताम्बर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः। आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्य प्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रय महाकाल मृत्युं जेतुं न संशयः। प्रबुद्धो च प्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूतांबर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा। मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्य प्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रय महाकाल मृत्युं जेतुं न संशयः। प्रबुद्धो च प्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। ॐ देवादिदेव देवेश सर्वप्राणभूतांबर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिना जीवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युं जेतुं न संशयः। हेमाद्रिशिखराकार सुधावीची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषः गन्धर्वाप्सरश्चैव सिद्धविद्याधरस्तथा साध्यश्च वसवो रुद्रास्तथाश्विनिसुताबुभो मरुतश्च दिशो नागः स्थावरा जङ्गमास्तथा मदतो दहनार्थं हि प्रासिपट्प्राणराशयः जितः सोऽपि त्वया ध्यानात् मृत्युं जेतुं न संशयः। येन ध्यायन्ति परां मूर्ति पूजयन्त्यमरादयः न ते मृत्युं वशं यान्ति मृत्युं जेतुं न संशयः। त्वमोंकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्युं जेतुं न संशयः। स्थावरे जङ्गमे वापि यावत्तिष्ठति देहग जीवत्यप्रत्यलोकोऽयं मृत्युं जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापीन् सदाशिव कालत्रयमहाकाल मृत्युं जेतुं न संशयः। प्रबुद्ध्यो च प्रबुद्धे च त्वमेव सृज्यते जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योनित्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः। इति महामृत्युञ्जय स्तुतिः सम्पूर्णम्।